नमांसि सर्वेभ्यो नमः। रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अहम् अत्र लैव् आगतः इति मन्ये। अस्य कार्यक्रमस्य आयोजकेभ्यः संस्कृतभारत्याः जयपुरप्रान्त्यस्य कार्यकर्तृभ्यः बहून् धन्यवादान् व्याहरामि। यदत्र कालिदासदिने आषाढस्य प्रथमदिवसे भगवतीं जानकीं कालिदासदृशा वर्णयितुं माम् उक्तवन्तः ते। अस्य अवसरस्य कृते अनेके धन्यवादाः निवेद्यन्ते। अत्र किञ्चित् कालात् पूर्वमेव कैश्चित् छात्रैः राष्ट्रियता विषये अपि कश्चित् सम्पुटः देयः इति अहम् आगृहीतः। अतः तमपि अनुरोधं निराकर्तुम् अशक्नुवन् अस्मिन्नेव विषये राष्ट्रियताम् अपि संगुम्फ्य इदं वाङ्मुखं प्रवर्तयामि। कालिदासः भगवती जानकी राष्ट्रियता इति अद्य विषयः। इदानीं ध्वनिः श्रूयते वा? यदि भवद्भिः श्रूयते इति कमेण्ट् क्रियते चेत् इदानीं ध्वनिः श्रूयते वा पवनवर्यः? ध्वनिः श्रूयेत इति चिन्तयन् अहं वदामि। राष्ट्रियता नाम का इति प्रथमतः अहं निवेदयितुम् इच्छामि। तत्र राष्ट्रियस्य भावः, राष्ट्रियस्य कर्म वा राष्ट्रियता इति वक्तुं शक्यते। अस्मासु राष्ट्रियता अस्ति इत्यस्य कः अर्थः? राष्ट्रवासिषु आत्मीयत्वं वर्तते। अनन्तरं राष्ट्रस्य सर्वेषु अपि भागेषु, सर्वेषु अपि प्रदेशेषु समानः आदरः, समाना प्रीतिः, समानः प्रेमा स्यात्। इदं मदीयम्, इदं तदीयम् इति युष्मदस्मत् प्रत्ययगोचरत्वं न स्यात्। एवं राष्ट्रविषये एतादृशी भावना भवति चेत् सा एव राष्ट्रियभावना इति वक्तुं शक्यते। परन्तु विविधाभिः भाषाभिः, विविधैः कर्मकाण्डैः, विविधैः अनुष्ठानैः च भिन्ने अस्मिन् देशे एकैव राष्ट्रियभावना जाग्र्यात् तदर्थम् एकं सूत्रम् आवश्यकं। किं तत् सूत्रं? कथं सर्वेपि जनाः परस्परम् एकत्वभावनाम् अनुभवितुं पारयेयुः। इदानीं वयं पश्यामः अमेरिकादेशे तद्देशस्य राष्ट्रगीत निर्मातायः तस्यैव मूर्तिं पातयन्तः जनाः दृश्यन्ते। एवं परस्परं जनमनस्सु विभेदकारिणी भावना मा भूत्, ऐक्यभावना स्यात् इत्यत्र बन्धनसूत्रम् एकम् आवश्यकं भवति। किं तत्? यथा एकम् उदाहरणं वदामि। कश्चित् वार्ताहरः वर्तते, वार्ता
प्रवाचकः वर्तते दूरदर्शने इति मन्यताम्। सः कथयेत् अहम् अद्य आगन्तुं न पारयामि, मम पादयोर्वेदना वर्तते इति वदेत्। परन्तु अधिकारी किं ब्रूयात्, न पादयोः खलु भवतः वेदना वर्तते, मुखे तु नास्ति, भवतां मुखेनैव वार्ता वाचनीया वर्तते, अतः आगच्छतु भवान् इति सः आह्वयेत्। अस्य कः अर्थः? तस्य स्वकार्यसाधने एव व्यग्रता वर्तते। तस्य पादयोः शिरसि वा वेदना अस्ति चेत् तस्य चिन्ता नास्ति। परन्तु यः तस्य पुरुषस्य चेतनं जानाति, तस्य पुरुषस्य आत्मनि एव तस्य प्रेम स्यात्, तर्हि एवं कदापि न ब्रूयात्। अतः मम शरीरस्य अस्मिन् भागे एव स्वार्थसाधकता वर्तते इति यदा पर्यन्तम् अस्माकं बुद्धिर्भवति तावत्पर्यन्तं प्रेम न जायते। तथैव देशेपि देशस्य अस्मिन् भागे एव, अस्मिन् अंशे एव मम स्वार्थसाधकता वर्तते, अत्रैव मदीयता वर्तते इति यावत्पर्यन्तम् इयं भावना वर्तते, तावत्पर्यन्तं सम्पूर्णे राष्ट्रे अस्माकं प्रेम न भवेत्। अतः अस्माकं भावना कीदृशी स्यात्? यथा शरीरस्य एकेन अङ्गेन उपकुर्वन् अयं मम वर्तते, मदीयः अयम् एकेनैव अङ्गेन उपकुर्वन् वर्तते इति यावत्पर्यन्तं चिन्ता वर्तते, तावत्पर्यन्तं तस्मिन् प्रेम न जायते। अतः प्रेम यदि जागरणीयं चेत् तर्हि तदात्मतत्त्वं विज्ञाय तदात्मतत्त्वेन सह परिचयं दृढं कृत्वा एव यथा मनुष्येषु प्रेम भवति, देशेपि तथैव देशस्य अस्मिन् भागे अहं वर्ते, अनया भाषया अहं व्यवहरामि, अतः इयमेव भाषा मम, अयमेव क्षेत्रविशेषो मम इति यावत्पर्यन्तम् अस्माकं चिन्तनं भवति, तावत्पर्यन्तम् अखण्डा राष्ट्रीयभावना न स्यात्। तदर्थं देशेपि काचित् एका चेतना अङ्गीकर्तव्या भवति, एकं चैतन्यम् अङ्गीकर्तव्यं भवति। अतः राष्ट्रम् एकचेतनाधिष्ठितं, सम्पूर्णस्य राष्ट्रस्य अधिष्ठाता एकः कश्चित् चेतनः वर्तते, राष्ट्रपुरुषः कश्चित् वर्तते इति यावत्पर्यन्तम् अस्माकं भावना न स्यात्, तावत्पर्यन्तं राष्ट्रीयता इति केवलं वाग्विलासः एव स्यात्। तत्र द्वेधा अस्माभिः इयं भावना सम्पादयितुं शक्यते। ये तावत् ज्ञानिनः सन्ति, विवेकिनः सन्ति, अध्यात्मं जानन्ति, तैः तावत् एकात्मना अधिष्ठितः अयं देशः इति विवेक्तुं शक्येत। ये तथा न सन्ति तैः किं ज्ञातव्यम्? अस्मादृशाः पामराः ये सन्ति तैः किं ज्ञातव्यम्? नायकाधिष्ठितमिदं राष्ट्रम् इति वा ज्ञातव्यम्। सर्वस्यापि अस्य राष्ट्रस्य नायकः एकः स्यात्, येन वयं सम्बद्धुं शक्नुमः। यथा मम अयं नायकः, तथा बहुदूरे वर्तमानस्य, सुदूरे दक्षिणे वा, सुदूरे पूर्वस्यां दिशि वा, पश्चिमायां दिशि वा, उत्तरस्यां दिशि वा, कुत्रापि वर्तमानः सोऽपि तन्नायकसम्बद्धः इति एकनायक अधिष्ठितत्वं यदि जानीमः तर्हि परस्परं प्रेम जायते। इदानीम् अस्य देशस्य सन्दर्भे वदामः नायकः कः इति। नायकः कः निर्णेतुं शक्यते? यः चरित्रवान् स एव नायकः। नायकस्य चरित्रं बहुधा वर्णितम्, अनेके नायकाः वर्णिताः, परन्तु एकः नायकः यथा जनमनस्सु एतावत्पर्यन्तं शास्ति, तादृशः नायकः अभूतपूर्वः एतावता कोऽपि अन्यः न जातः।
अनेकैः कविभिः स एव गीतः। अनेके समाज उद्धारकाः, अनेके चिन्तकाः यमेव नायकीकृत्य, यमेव आदर्शीकृत्य स्वस्य स्वस्य आन्दोलनं प्रवर्तितवन्तः। सः नायकः आदिकाव्यम् आरभ्य संख्यातीतानि काव्यानि गीतानि विविधासु भाषासु विविधाभिः कथावस्तुप्रक्रियाभिः च गीतः सः नायकः श्रीरामचन्द्रः एव। अतः अस्य देशस्य सर्वस्यापि कश्चिदेकः नायकः अस्ति यः सर्वान् अस्मान् एकेन सूत्रेण बन्धुं समर्थः, तर्हि सः रामः एव। रामसम्बन्धः एव वस्तुतः राष्ट्रीयतायाः एकः आधारः। इदानीं सर्वेपि वयं गम्भीरं चिन्तयामः चेत् वयं जानीमः यत्र रामसम्बन्धः अस्ति, लवपुरं निर्मितवान्, लाहोर् निर्मितवान्, तक्षशिलायामपि रामसम्बन्धः आसीत्, दक्षिणदेशेपि रामसम्बन्धः आसीत्। अत्र रामः पुष्करे रामः दशरथश्राद्धं कृतवान्। सर्वत्रापि तत्र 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 रामकथाः अस्मिन् देशे जाताः घटिताः इति श्रूयते। सर्वोऽपि जनः देशस्य तत्र तत्र कोणेषु निवसन् रामकथया आत्मानम् अपि सम्बद्धुं पारयति। अतः यः जनः रामसम्बन्धम् आत्मनि अनुभवति सः देशस्य सुदूरे कोणे विद्यमानेनापि जनेन ऐक्यभावनां स्थापयितुं प्रभवति। रामसम्बन्धं नानुभवति चेत् तेन कदापि राष्ट्रीयभावना, राष्ट्रीयता अनुभवितुम् अनुष्ठातुं वा न शक्यते। अतः रामसम्बन्धम् अन्तरा, रामसम्बन्धं विना शतेनाप्युपायैः सहस्रेणाप्युपायैः राष्ट्रीयता जागरणीया चेत् तत् असम्भवम् इति मम भाति। राष्ट्रीयतायाः एकः आधारः रामसम्बन्धः वर्तते। अस्तु, सर्वस्यापि जनस्य रामे बन्धस्य हेतुः कः? किमर्थं रामे एव? वयं पश्यामः सर्वत्र गीतेषु, लोकगीतेषु वनवासिनां संस्कृतौ, अनन्तरं ये तावत् कृषकाः सन्ति, कर्षकाः भवन्ति, ते यदा धान्यानि वपन्ति तस्मिन् समये तैः गीयमानेषु गीतेषु सर्वत्र राम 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 इति आगच्छति। शोककालेपि राम, हाय राम, अडा राम, ओ राम इति रामनाम आगच्छति। हर्षकालेपि रामनाम आगच्छति। गृहे अपत्यं जायते चेदपि रामनाम आगच्छति। कश्चित् पञ्चत्वं गच्छति, म्रियते चेदपि रामनाम एव आगच्छति। रामेण सह अयं तादृशः सम्बन्धः कुतः? रामे अस्य सम्बन्धस्य बन्धस्य हेतुः कः इति चिन्त्य चेत् तस्य दिव्यत्वं न। दिव्यपुरुषाः अनेके अजायन्त अस्यां भुवि। तस्य शासनकौशलमपि न। शासनकुशलाः अपि अनेके राजानः अभूवन्। पितृभक्तिः मातृभक्तिः अपि न। तर्हि किं तर्हि? इदं वक्तुं शक्यते सर्वस्व अपहरणे जातेपि महत्यां विपदि समागतायामपि तां विपत्तिम् अतिक्रम्य पुनः पूर्वस्याः अवस्थायाः अपि अतिसमुज्ज्वलेन रूपेण श्रीमत्वेन प्रकाशनसामर्थ्यम् इदं यदस्ति श्रीरामचन्द्रस्य चरित्रे इदं महदद्भुतम्। 12 एव वयसि महती विपदागता। विश्वामित्रः महर्षिः नीतवान् श्रीरामभद्रं सानुजं राक्षसैः सह त्वया युद्धं कर्तव्यम् इति उक्तवान् महर्षिः। 12 वयसि विद्यमानस्य बालस्य कृते महती विपदेव। ततः जयमाप्य शुशुभे रामः। ततः परं
जन्या विपत्, ततः परं राज्यभ्रंशजन्या विपत्, ततः परं सीतापहारजन्या विपत्। सीतापहाररूपा या विपत् सा एव विपत् मुख्या भवति श्रीरामायणे। तदनन्तरं पुनः सीतावाप्तिः, वानरैः सह सख्यं, विभीषणशरणागतिः, विभीषणाय अभयप्रदानं, लङ्काविजयः, तत्र राक्षसैः सह युद्धं, रावणवधः इत्यादिकं तत्सर्वं कृत्वा पुनः भगवत्याः सीतायाः अवाप्तिः, ततः पुनः या शोभा वर्तते रामभद्रस्य, तत्र अज्ञात्वा एव अस्माकं मनसि यतीमपि विपदम् अनुभूय तस्याः अपि विपदः उत्थाय अनेकेषु पातेषु आगतेषु सत्स्वपि तान् पातान् समतिक्रम्य पुनरुत्थाय पूर्वापेक्षया अधिकसमुज्ज्वलरूपेण प्रकाशनसामर्थ्यं भगवतः रामभद्रस्य यदस्ति तदेव सर्वैरपि जनैः आस्वाद्यते, अज्ञात्वैव आस्वाद्यते इति प्रतीयते। इदानीम् अस्माभिः इदं ध्येयं, भगवतः रामचन्द्रस्य योऽयं गुणः पुनः प्रकाशनसामर्थ्यं, विपदन्तरं पुनः प्रकाशनसामर्थ्यम् इति, तत्र सीतापहरणानन्तरं पुनः सीतावाप्तिः, मध्ये भगवतः यः विपत्, सीतायाः भगवत्याश्च समवाप्तिः, तत्र भगवतः यावान् प्रयासः, यावान् उद्योगः प्रतीयते, तावानेव उद्योगः, तावानेव प्रयासः भगवत्याः सीतायाः अपि वर्तते। सीतापतित्वं, सीताभर्तृत्वं रामेण सह जनानां सम्बन्धस्य मुख्यो हेतुः। सीतां रक्षितवान् रामः, अतः सर्वान् अस्मान् अपि रक्षेत्, महतीभ्यः विपद्भ्यः अस्मान् उद्धर्तुं समर्थः अयम् इति जनमनस्सु अस्ति। परन्तु सीतायाः रक्षणे रामस्य स्वयं सीतायाः अपि महान् योगः वर्तते। सीतायाः विषये वाल्मीकिनैव भगवता उक्तं, स्वेन वृत्तेन रक्षिता इति। अन्यः कोऽपि तां रक्षितुम् आवश्यकः नास्ति, स्वतः स्वेनैव वृत्तेन इयं रक्षिता इति उच्यते। तत्र सुन्दरकाण्डे स्वयं भगवती सीता कथयति रावणं प्रति, असन्देशात्तु रामस्य तपसश्चानुपालनात् न त्वां कुर्मि दशग्रीव भस्मार्हतेजसा। एतावत्पर्यन्तं रामः किं संकल्पं करोति इति अहं न जानामि, अतः त्वां भस्म न करोमि इति स्वयं सीता कथयति। पुनश्च कथयति, शरैश्च संकुलां कृत्वा लङ्कां परबलार्दनः मां न येद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् इति। अहं यद्यपि त्वां नियन्त्रयितुं समर्था, तथापि हनुमान् आगत्य कथयति, देवी मत्पृष्ठमारोह भामिनी, अहम् इदानीमेव भगवत्सकाशं त्वां प्रापयामि इति हनुमता कथिता देवी कथयति, न शरैश्च संकुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् इति। भगवतः रामस्य आश्रितजनरक्षणम् इति यद् व्रतं वर्तते, रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता, स्वजनरक्षणं यः रामस्य सञ्जातः तस्य रक्षणं, बहुतरदोषेषु सत्स्वपि दोषान् अविगणय्य रक्षिष्यति इति यद् व्रतं वर्तते, तद्व्रतं तेन पालनीयं। मया स्वस्य रक्षणं स्वयमेव न कर्तव्यं, रामगुणस्य प्रकाशः स्यात् इति भगवत्याः वृत्तस्य भूयान् अनुग्रहः वर्तते। रामस्य अभिरामतरत्वं जनानां मनस्सु यद्भासते, तत्र रामस्यैव अभिरामतरत्वं यद्भासते, तत्र देव्याः चरित्रस्यापि महद्योगदानं वर्तते। अतः भगवतः रामस्य सीताभर्तृत्वं, सीतारक्षकत्वं, सीतापतित्वमेव महान् गुणः। अतः एव सीताराम राष्ट्रदेवता वर्तते, युगलमूर्तिः इयम्। इदानीं
कालिदासमधिकृत्य वक्तव्यं। एतावता प्रस्तावनारूपं किञ्चिदुक्तं। राष्ट्रियता का, राष्ट्रियतायां रामस्य सीतायाश्च, रामभावनायाः सीताभावनायाश्च कीदृशं योगदानं भवति इति एतावता अत्यन्तं संक्षेपेण उक्तम्। इदानीं कालिदासः कीदृशः कविः? स्वयं ध्वन्याचार्यैः उच्यते, आनन्दवर्धनैः। अतिविचित्रकविपरम्परावाहिनी अस्मिन् संसारे कालिदासप्रभृतयः द्वित्राः पञ्चशः वा महाकवय इति गण्यन्ते इति उपश्लोक्यते। कालिदासः कालिदासतुल्यः तस्य आनन्दवर्धनाचार्यस्य मनसि कालिदासतुल्यः अपरः कविः नागतः। द्वित्राः पञ्चशः इति कथयति सः। व्यासं वाल्मीकिं भासं वा कदाचित् सङ्गृह्णीयात्। सोऽपि महाकविः सर्वत्र निर्बाधं काव्यानि गायति, परन्तु यदा रामचरितं वक्तुम् आरभते, रघुवंशं वक्तुम् आरभते, मंदः कवियशः प्रार्थी इति आत्मनः असामर्थ्यं व्यनक्ति। सोऽहमाजन्मशुद्धानाम् आफलोदयकर्मणाम् इत्यारभ्य रघुवंशे ये राजानः तेषां गुणान् कथयति। वस्तुतः सर्वेषामपि एतेषां गुणानां पर्यन्तभूमिः श्रीरामचन्द्रः एव इति स्पष्टं प्रतीयते। श्लोकशः चरितशः आकलयामश्चेत् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः इति तेषां राज्ञां गुणैः अहम् आकारितः परवशीकृतः तच्चरितानि गायामि इति लिखति। एवम् अनेक राजर्षिचरितवर्णनव्याजेन वस्तुतः कालिदासः राष्ट्रस्यैव चरितं वर्णयां बभूव इति वक्तुं शक्यते। रघुमहाराजस्य दिग्विजयावसरे तं प्रदेशं कथं तस्य प्रदेशस्य अनितरसाधारणैः विशेषैः वर्णयति इति रघुवंशपाठकैः स्वयम् अनुभवितुं शक्यते। सम्पूर्णमपि राष्ट्रम् एकनायकाधिष्ठितं वर्णयति अयं महाकविः। यावत्पर्यन्तं रामराजा नासीत् तावत्पर्यन्तम् इदं राष्ट्रम् एकनायक अधिष्ठितं। रघुकुल सम्भवैः राजभिः एव राजन्वती इयं भूमिः इति स्पष्टमेव कथयति। कामं नृपाः सन्तु सहस्रशोऽन्ये राजन्वतीम् आहुरनेन भूमिम् इति अजमहाराजं प्रकृत्य कथयति। अतः इयं सर्वापि भूमिः एकेनैव राज्ञा राजन्वती इति एकनायकाधिष्ठितत्वं प्रतिपादयति। परन्तु सम्पूर्णराजचरितानां विश्रान्तिस्थानमेकं श्रीरामचरितं वर्णयन् राष्ट्रवृत्तस्य आत्मतत्त्वमेव प्रख्यापयामास। तत्र रामचरितवर्णनव्याजेन इदं राष्ट्रम् एक आत्माधिष्ठितम् इति प्रतिपादयति अयं कविः। अस्य सर्वस्यापि राष्ट्रस्य एकः रामः नायकः इति न तत्र कवेः विवक्षा, किन्तु अस्य सर्वस्यापि राष्ट्रस्य एकः आत्मा रामः इति प्रतिपादयितुम् इच्छतीव। तत्रापि तत् कथम् इति बहुत्र श्लोकेभ्यः अस्माभिः सङ्गृह्य व्यञ्जनया अयमर्थः निरूपणीयः भवति। परन्तु अद्य तावत् अवकाशः भगवत्याः जानक्याः विषये वर्तते इति रामचरितवर्णनवेलायां कथं रामः राष्ट्रस्य आत्मा इति प्रतिपादयन् प्रतीयते महाकविः। इतरेषां राज्ञां वर्णनवेलायां कथं तैः राजभिः अयं देशः एकनायकाधिष्ठितत्वं लभते इति प्रतिपादयति इति सम्यक् अस्माभिः विशकलयितुं शक्यते। अत्र इदानीं श्रीरामचन्द्रस्यैव एतद्देशात्मत्वम्, अस्य देशस्य आत्मा स एव। अतः यावता
श्रीरामसम्बन्धः रामेण सह अस्माकं सम्बन्धो न स्यात्, रामेण सह परिचयो न स्यात्, तावत्पर्यन्तं राष्ट्रियभावना वस्तुतः न सम्भवेत्। यदि कश्चित् रामेण सह सम्बन्धविच्छेदं कुर्यात् सः अस्य राष्ट्रस्यापि खण्डशः दर्शनं कुर्यादेव, अवश्यं कुर्यात्। इयं मम भाषा, इदं मम प्रदेशस्य योगदानं, मम प्रदेशम् अन्यस्मात् प्रदेशात् भिन्नम् इति भावना अवश्यं स्यात् यदि रामेण सह सम्बन्धविच्छेदः स्यात्। इदमस्तु, कदाचित् इदं राजनीतिपरकमपि भवेत्। इदानीं भगवतीं सीतां कथं वर्णयति अयं कविः इति द्रष्टव्यं। यः राष्ट्रस्य आत्मा श्रीरामः, तस्यापि आत्मभूता भगवती वर्तते, जानकी वर्तते। प्रथमतः जानकीं कथं परिचाययति अयं महाकविः इति द्रष्टव्यं। भगवतः श्रीरामस्य अवतारसमये साक्षादेव कविः वदति रामः जातः इति। रामः अभिरामः अस्ति, अतः अस्य राम नाम राम इति वसिष्ठः कृतवान्। परमपुरुषः व्योम्नि विष्णुः रामत्वेन अवतीर्णः इति साक्षात् कथयति। परन्तु भगवतीं सीतां परिचाययन् नाम नोच्चारयति। किं वदति? मैथिलः सपदि सत्यसङ्गरः राघवाय तनयाम् अयोनिजाम् इति अयोनिजात्वं, भगवत्याः अयोनिजत्वं कथयति। तन्नाम मनुष्ययोनौ ये जाताः तेषाम् इमे गुणाः सम्भवन्ति, तेषाम् इमे दोषाः सम्भवन्ति इति वयं जानीमः। परन्तु महतीं पीडां सहमाना अपि दोषलेशम् अनाविष्कुर्वन्ती जानकी मनुष्ययोनौ जाता इति वक्तुं न शक्यते। मनुष्यसाधारणी अस्याः सहनशीलता नास्ति, अलौकिकी एव अस्याः सहनशीलता, अलौकिकी एव अस्याः गुणसमुदायः इति ख्यापयन्निव अयोनिजाम् इत्येव तां कथयति। मैथिलः सपदि सत्यसङ्गरः राघवाय तनयाम् अयोनिजाम् इति। पुनः राघवाय तनयाम् अयोनिजां रूपिणीं श्रियमिव न्यवेदयत् इत्यत्रापि श्लोकद्वयेन सीतायाः रामेण सह विवाहं वर्णयति। संक्षेपेण राघवचरित्रं रामचरितं वर्णयन् अयं कविः श्लोकद्वयेन सीतारामयोः विवाहं वर्णयति। उभयत्रापि भगवतीं सीताम् अयोनिजाम् अयोनिजाम् इत्येव निर्दिशति। अस्य कवेः अनेन निर्देशेनैव ज्ञायते अयं कविः भगवतीं सीतां, भगवत्याः सीतायाः गुणान् कथम् अनुभवति, तैः गुणैः कथं विद्धा वर्तते, अतिमानुषं गुणसमुदायं कथम् अनुभवति इति। ततः परं भगवत्याः सीतायाः तत्र तत्र चर्चा वर्तते। यत्र यत्र वर्तते तादृशानि स्थलानि पश्यामः। यदा श्रीरामाय वनगमनादेशः भवति तदा भगवान् वनं गन्तुं प्रस्थितः। स सीता लक्ष्मणसखः इति वदति। कः अभिप्रायः? सखः, सखा शब्दस्य अर्थः कः? समानानि खानि ययोस्तौ सखायौ। खं नाम इन्द्रियं, खशब्देन इन्द्रियम् उच्यते। इन्द्रियं तावत् इन्द्रियाणि ज्ञानसाधनानि भवन्ति। सुखज्ञानं जायते, सुखसाधनं तेन अनुभूयते चेत् मयापि अनुभूयते, तेन दुःखम् अनुभूयते चेत् मयापि अनुभूयते। यथा तस्य खम् इन्द्रियं तथापि ममापि खम्। ययोः द्वयोः एवं भावना वर्तते, तौ एव सखायौ इति उच्यते। समानसुखदुःखित्वं। भगवतः पीडायां पीडा, भगवतः उत्कर्षे उत्कर्षः, रामस्य लाभे लाभः, रामस्य हानौ हानिः
इति चिन्तनं भगवत्याः सीतायाः वर्तते, लक्ष्मणस्य च वर्तते इत्यतः स सीता लक्ष्मणसखः इति रामसुखसुखित्वं रामदुःखदुःखित्वं सीतायाः लक्ष्मणस्य च प्रतिपादितं महाकविना कालिदासेन अत्र सीतायाः विषये। सीतायाः सौकुमार्यं, सीतायाः पातिव्रत्यं, गुणाञ्च अनुसन्धानः, तत्र तत्र रामचन्द्रस्य अतिशयधर्मशीलत्वम् अपि कदाचित् कटाक्षयति इव प्रतीयते कालिदासः। एकत्र कथयति, रामोऽपि सह वैदेह्या वने वन्येन वर्तयन् चचार सानुजः शान्तः वृद्धेक्ष्वाकुव्रतं युवा। रामोऽपि सह वैदेह्या, रामः अयं रामः, परन्तु सा सीता इति न कथयति इदानीमपि। रामोऽपि सह वैदेह्या, विदेह राजकुमारी वर्तते, राजसुखोचिता इयं, दुःखानाम् अनुचिता इयं, परन्तु वैदेह्याः सह वर्तमानः अयं रामः कथं जीवनं यापयति? वन्येन वर्तयन्, वने वने वर्तते इत्येव कष्टं। वन्येन वर्तते, वन्यं नाम वने एव लभ्यानि यानि मूलफलानि सन्ति, तैः एव उदरभरणादिकं कुर्वन् वर्तते। एकाकी करोति चेत् चिन्ता नास्ति, वैदेह्याः सह करोति, सानुजः करोति, उपकारी कोऽपि नास्ति, सहयोगी कोऽपि नास्ति इत्यपि न। अनुजः उपकारी वर्तते, सहयोगी वर्तते, सः कदाचित् राजभोगमपि वने निर्मातुं समर्थः। तम् आदिश्य राजभोगं निर्माप्य सीतायै देयं, परन्तु वन्ये नैव वर्तयते इत्यहो क्लेशम्, इत्यहो कष्टम् इति दुःखम् अनुभवन्निव कथयति। तथापि शान्तः, सीतायाः इदं दुःखं दृष्ट्वा अशान्तेन खलु रामेण भाव्यं, परन्तु शान्तः वर्तते। अयं तु युवा, परन्तु सीता बाला वर्तते। यं वृद्ध इक्ष्वाकु व्रतं धारयति, रासिक्यं हृदि किमपि नास्ति, रासिक्यं सर्वम् अयोध्यायामेव त्यक्त्वा आगतवान् इव विदेहराजतनयां सह कृत्वा, विदेहराजतनयया सह वर्तमानः एवं तपस्याम् आचरति इत्यहो कष्टं, तामपि तपस्यायां नियुङ्क्ते इत्यहो कष्टम् इति कथयन्निव भाति। अतः जानक्याः देव्याः सत्यपि सौकुमार्ये, सत्यपि राजभोगयोग्यत्वे, भगवता सह तपोनुष्ठाने तस्याः यः वेगः, तं वेगं निरीक्षमाणः कविः वर्णयितुम् अपारयन्, तस्याः तपोवेगम् अयमेव कविः पार्वत्याः अतिकठिनं तपः वर्णितवान्। परन्तु जानक्याः तपः वने वन्येन वर्तयितृत्वं सोढुम् अशक्नुवन्निव रामं सोत्प्रासं कटाक्षयति। तत्र पुनः कथां वर्णयन् मध्ये मध्ये असम्भावितरूपेण सीतायाः वर्णनं करोति अयं महाकविः। झटिति कथय चित्रकूटवर्णनं करोति, तत्र जयन्तेन काकेन कृतम् अपराधं वर्णयति। ततः परं चित्रकूटे भरतागमनात् परम् अनेके जनाः पुनः पुनः आगच्छेयुः, तपस्यायां विघ्नः स्यात् इति मत्वा भगवान् चित्रकूटस्थलीं जहौ। भगवान् दक्षिणां दिशं प्रययौ इति वर्णयति। पुनः दक्षिणायां दिशि या कथा जायते, या घटना सम्भवन्ति, तासां घटनानां तासां कथानां वर्णनं विहाय किं कथयति मध्ये एव, बभौ तमनुगच्छन्ति विदेहाधिपतेः सुता प्रतिषिद्धापि कैकेय्या लक्ष्मीरिव गुणोन्मुखी। श्रीरामचन्द्रम् अनुगच्छन्ति भगवती सीता। सीता इति न कथयति, अहं वदामि तत् किं कथयति, विदेहाधिपतेः सुता, विदेहानाम् अधिपतेः सुता श्रीजानकी लक्ष्मीरिव गुणोन्मुखी। अतः वने सञ्चरितुम् अनर्हापि,
वने वन्येन वर्तयितुम् अनर्हापि पद्भ्यां चलितुम् अनर्हापि आतपे भ्रमितुम् अनर्हापि तम अनुगच्छति साक्षात् लक्ष्मीरिव वर्तते। यथा लक्ष्मीः कोशे रक्ष्यते तथैव इयं रक्षणीया वर्तते। परन्तु रामम् अनुगच्छति। किमर्थम् अनुगच्छति? गुणोन्मुखी। रामगुणे औन्मुख्यं वर्तते, रामगुणविद्धा वर्तते। अतः सीतायाः अत्र वैराग्यं प्रतिपादितं कविना। राज्यसुखे अस्याः वैराग्यं, शासने अस्याः वैराग्यं, धनसम्पत्सु अस्याः वैराग्यं, भर्तृसुखे अपि अस्याः वैराग्यं। कुत्र औन्मुख्यं कुत्र वर्तते? रागः कुत्र वर्तते? पतिगुणेषु। गुणोन्मुखी पतिगुणेषु। गुणशब्देन पातिव्रत्यगुणः इत्यपि उच्यते। पातिव्रत्यगुणे एव अस्याः अन्मोख्यं वर्तते। एवं पतिपरायणा सीता व्यञ्जिता, अतिसूक्ष्मैः शब्दैः तत्र तत्र व्यञ्जिता। तो यदा अस्माभिः रघुवंशस्य 12 सर्गः पठ्यते तर्हि सम्पूर्णम् अपि रामायणम् अस्माभिः हृदि निधेयं भवति। तदा एव अयं कविः किं कथयितुम् इच्छति इति प्रायः अस्माभिः ज्ञायेत। अत्रैव शूर्पणखा घटनासन्दर्भे किं कथयति? सा सीता सन्निधावेव तं वव्रे कथितान्वया अत्यारूढो हि नारीणाम् अकालज्ञो मनोभवः इति वर्णयति। अत्र एवकारः वर्तते। सा सीता सन्निधावेव, शूर्पणखा सीता सन्निधावेव तं वव्रे इति। या सीता सम्पूर्णं राज्यसुखं त्यक्त्वा सम्पूर्णम् ऐश्वर्यं विहाय रामम् अनुसरन्ती वनमागता, तस्याः सन्निधावेव सा सुखं कामयते इत्यर्थः। सर्वं सुखं विहाय रामसेवां कर्तुमेव आगता सीता। पतिसुखे सुखं, पत्युः दुःखे दुःखम् अनुभवन्ती इयमागता। एतस्याः सीतायाः समक्षम् इयं तावत् कामसुखम् इच्छन्ती आगता। सा सीता सन्निधावेव इति एव कारण अयमर्थः व्यज्यते। व्यज्यमानः एव अयमर्थः सूचितश्चापि। अत्यारूढो हि नारीणाम् अकालज्ञो मनोभवः इति वाक्येन। इतः ततः परम् अयं कविः भगवत्याः सीतायाः अत्यद्भुतं गुणं वर्णयति। सम्पूर्णस्यापि रामायणस्य सारभूतं गुणं वर्णयति श्लोकार्धेन। हनुमान् भगवतीम् अन्विषन् सागरं तीर्णः भगवतीं सीतां ददर्श। तत्र कथं ददर्श? तत्र उक्तं दृष्टा विचिन्वता तेन लङ्कायां राक्षसी वृता जानकी विषवल्लीभिः परीतेव महौषधिः। इममेव गुणं निमित्तीकृत्य सीतायाश्चरितं महत् इति रामायणमुच्यते। कः गुणः अत्र प्रतिपाद्यते? राक्षसी वृता जानकी विषवल्लीभिः परिवृता महौषधिरिव दृष्टा इति श्लोकार्थः। स्पष्टं ज्ञायते राक्षस्यः विषवल्लीतुल्याः, जानकी च महौषधितुल्या इति। कः अर्थः? विषवल्लीनां किं कार्यं? किमपि अकृत्वापि परसन्तापनं विषवल्लीनां कार्यं। विषवल्यः भवन्ति चेत् ताभिः विषवल्लीभिः किमपि न करणीयं। सत्तया एव ताः विषलताः समीपस्थान् पीडयन्ति, समीपस्थानां प्राणान् अपहरन्ति। विषवल्लीनां विषलतानाम् अयं स्वभावः। स्वजन्येन विषवायुना परपीडनम् इति विषलतानां स्वभावः। महौषधिः किं करोति? स्वसत्तया एव सर्वान् सुखयति। महौषध्या किमपि न करणीयं। महौषधि सान्निध्येनैव लक्ष्मणेन सञ्जीवन्याः आघ्राणमेव कृतं। सञ्जीवन्याः पानं कृतमिति नास्ति, सञ्जीवनी आघ्राणेनैव चैतन्यम् आगतम्। अतः महौषधि सन्निधानेनैव, महौषधीनाम् अयं स्वभावः, स्वकीयसन्निधानेनैव
उज्जीवनं मृतप्रायस्यापि उज्जीवनं महौषधीनां स्वभावः। अत्र किं कथयितुमिच्छति अयं महाकविः इति यदि अस्माभिः ज्ञातुम् इष्यते तर्हि रामायणसारः अस्माभिः ज्ञातव्यः भवति। तद् रामायणे किमुक्तं, यदा त्रिजटा आगच्छति भगवत्याः सीतायाः समीपे, अन्याः सर्वाः अपि राक्षस्यः सीतां तर्जयन्त्यः भवन्ति। त्वां वयं खादामः, यदि अस्माकं रावणं भज भर्तारं, रावणमेव भर्तारं भज, स एव त्रिदशेश्वरः वर्तते, सर्वलोकेश्वरः वर्तते, यत् तस्य रावणस्य आदेशं न पालयसि चेत् हे सीते वयं त्वां खादिष्यामः, सूदाः ते अङ्गानि छेत्स्यन्ति, सुधाः किमर्थं, वयमेव इदानीमेव इमां खादावः इति बहुधा तर्जयन्ति, अपशब्दैः अवागुरन्ति, अपगोरयन्ति, तापप्रदाः भवन्ति। ताः राक्षस्यः त्रिजटा आगत्य ताः राक्षसीः कथयति, एवम् अस्याः अपगोरणं मा भूत्, तर्जनं मा भूत्, यतः मया अद्य भयङ्करः स्वप्नः दृष्टः, रामस्यैव विजयो भविता, रावणस्य पराजयः भवेत्, रावणस्य वधः भवेत्, इयं पत्या साकं पुनः अयोध्यां गच्छेत्, यदि अभयं भवत्यः वाञ्छन्ति तर्हि अस्याः एव शरणम् अस्माभिः प्रापणीयं भवति इति त्रिजटा कथयति। तदानीं राक्षसीभिः शरणवरणं न कृतं। सीता देवी स्वयमेव किं कथयति, यदि इदं तथ्यं भवेयं शरणं हि वः, अवोचद् यदि तत् तथ्यं, त्रिजटा यदवोचद् यदि तत् तथ्यं सत्यं भविष्यति तर्हि अहं भवतां शरणं भविष्यामि, रामात् भवतां भयं न भविष्यति इति सीता अभयं प्रददाति। तत्र बहुधा व्याख्यानानि वर्तन्ते। एकम् उदाहरणं वदामि। रावणवधानन्तरं भगवान् मारुतिः हनुमान् आगच्छति। अस्य सर्वस्यापि दृश्यस्य साक्षी हनुमान् वर्तते, राक्षसीभिः कथं पीडिता सीता इति। इदानीं सीतासमक्षम् अनुमतिं वाञ्छति हनुमान्। एताः राक्षस्यः भवतीम् अत्यन्तं पीडितवत्यः, अतः अहम् इच्छामि एतासां चित्रवधं कुर्याम् इति। तदानीं भगवती सीता कथयति, कार्यं करुणमार्येण न कश्चिन्नापराध्यति, न एताः राक्षस्यः न पीडनीयाः, एताः तदानीं रावणस्य वशे आसन्, तेन यथा आदिष्टाः तथा अकुर्वन्, इदानीम् एतासां पीडा न कार्या भवता। अस्मिन् संसारे कः अपराधं न करोति, न कश्चिन्नापराध्यति, सर्वोऽपि अपराधं करोति, सर्वोऽपि अपराधी। कस्य कस्य अस्माभिः दण्डः दातुं शक्यते, कार्यं करुणं, करुणैव कार्या, करुणम् इति शब्दस्य करुणा इत्यर्थः, अत्र दया एव अस्माभिः कार्या इति भगवती सीता कथयति। तत्र संसारसागरात् अस्माकं पापमेव प्रतिबन्धकं भवति पारगमने। अस्माकं पापानि समीक्ष्य एव भगवान् अस्माकं कृते सद्गतिं न ददाति। परन्तु भगवत्याः सीतायाः शरणवरणे सा सर्वाणि पापानि क्षान्त्वा भगवच्चरणं लम्भयते इत्ययम् अर्थः अत्र प्रतिपादितः इति सीताचरित्रे इति आचार्यैः उच्यते। अयमेव अर्थः महाकविना कालिदासः अत्र अनुसन्धित्सितः प्रतिपिपादयिषितश्च। जानकी विषवल्लीभिः परीतेव महौषधिः। अस्माभिरपि अस्मिन् संसारे बहूनि पापानि क्रियते, भगवन्तं प्रति अपचाराः क्रियते, स्वराष्ट्रं प्रति अपचाराः क्रियते, स्वधर्मं प्रति अपचाराः क्रियते। तैस्तैः अस्मत्कृतैः अपचारैः नितरां दूयेत चेतः पित्रोः, जगत्पित्रोः। अस्मत्कृतैः अपचारैः तप्ता अपि अस्मद्माता सकलजगन्माता जानकी महौषधिरिव अस्माकं तापं शमयन्ती एव वर्तते, न तु तेषां पापानां दण्डं दातुं
उत्सहते कदापि। अतः भगवत्याः जानक्याः शरणमेव अस्माकं कृते उज्जीवनप्रदम् इत्यमुम् अर्थम् अनेन श्लोकांशेन महाकविः प्रतिपादयति। जानकी विषवल्लीभिः परीतेवमहौषधिः इत्यत्र। ततः परं प्रियसन्देशैः जानक्याः शोकसन्तापं हरन् ततः सन्देशं नीत्वा गच्छति हनुमान् राघवसमीपम् इति कथा अग्रे सरति। युद्धस्य मध्ये एकं वर्णनम्। अथ रामशिरश्छेददर्शनोद्भ्रान्तचेतनां सीतां मायेति शंसन्ति त्रिजटा समजीवयत्। इदानीम् एतत् सर्वम् उच्यते चेत् कदाचित् पुरुषप्रधानस्य समाजस्य इयम् उक्तिः वक्तुं शक्येत, परन्तु यथा अस्ति तथा अहं वदामि। भगवतः रामस्य शिरश्छेदः, मायाशिरश्छेदः, शिरसः खण्डभूतं भागं रावणः प्रदर्शयति। तद्दृष्ट्वा सीतायाः प्राणाः एव उत्क्रान्ताः, जीवः एव उत्क्रान्तः इति कविः वर्णयति। शिरश्छेददर्शनोद्भ्रान्तचेतनामिति। पत्युः सुखे सुखं दुःखे दुःखम् इत्येव न भगवत्याः सीतायाः। पत्युः जीवने एव जीवनं। पतिर्नास्ति चेत् प्रियः, नास्ति चेत् अहमपि नास्मि। पत्युः सत्त्वे सत्ता, पत्युरभावे अभावः इति सीतायां द्रष्टुं शक्यते। अन्यत्र पत्युः सुखे सुखं दुःखे दुःखम् इति प्रायः अन्यत्रापि स्यात्, अपरासु अपि पतिव्रतासु, परन्तु भगवत्यां सीतायां पत्युः सत्तायां सत्ता, पत्युः सत्ता अभावे अभावः इति दर्शयितुम् इच्छति कविः अत्र। रामशिरश्छेददर्शन उद्भ्रान्तचेतनाम्, उद्भ्रान्त नाम विनिर्गत, उत्क्रान्त इत्यर्थः। सीतां मायेति शंसन्ति त्रिजटा समजीवयत्। मृतप्रायां सीताम् इयं माया रामस्य इदानीं सत्ता वर्तते इति कथयित्वा पुनः अजीवयत्, समजीवयत् इति मृतप्रायां सीतां पुनः रामस्य सत्ता श्रावणेन समजीवयत् इत्यत्र कविः वर्णयति। तत्रैव पुनः कामं जीवति मे नाथः इति सा विजहौ शुचं। मम नाथः जीवति, मम पतिः जीवति इति वार्तां श्रुत्वा सा शोकं विजहौ। तदानीमेव प्राङ्मत्वा सत्यमस्यान्तं जीवितास्मीति लज्जिता। परन्तु किञ्चित् कालात् पूर्वमेव तस्य शिरःखण्डं पश्यन्त्या मया तस्य इदानीं सत्ता नष्टा इति ज्ञातं। पुनः मम प्राणाः कथम् अनुक्रान्ताः, कथम् इदानीमपि अहं जीविता अस्मि इति लज्जिता सा इति वर्णयति। इत्थं तदधीनसत्ताकत्वम् इति यः सिद्धान्तः वर्तते, अयमपि वैष्णवानां कश्चित् सिद्धान्तः। तदधीनसत्ताकत्वम् इति सत्तापि भगवदधीना एव भवति, सत्तापि भगवदधीना एव अनुभवनीया इति यः अनुभव, अयं कविः वैष्णवो वा शैवो वा इति मास्तु, परन्तु यथा अयं भावनां विषयं जानाति, अन्तःस्थलपर्यन्तं तत्तत् पात्रस्य भावनां सम्यक् अनुभवितुं शक्नोति, प्रकटयति च, तथा अन्यत्र कविषु दुर्लभं। भगवत्याः सीतायाः इयं भावना व्यक्तरूपेण श्रीरामायणे न प्रकटिता। भगवत्सत्ताधीनसत्ताकत्वं बहुधा विस्तृते वर्णने कुत्रचित् अस्माभिः ज्ञातुं शक्येत, परन्तु एकस्मिन् पद्ये इयं भावना अनेन व्यक्ता। तदधीनसत्ताकत्वं भगवतः सत्ता अस्ति चेत् मम सत्ता अस्ति, भगवान् नास्ति चेत् अहमपि नास्मि इति या भावना वर्तते भगवत्याः सीतायाः, तां भावनां नवनीतरूपेण प्रदर्शितवान् अयं कविः। अस्मिन् समस्तेपि सन्दर्भे अस्माभिः किं ज्ञातुं शक्यते? भगवत्याः सीतायाः स्वकीयेन चरित्रबलेन, भगवद् आधीन्यबलेन स्वस्याः या रक्षा कृता, सा रक्षा भगवत्कृतरक्षातः अपि उत्कृष्टा वर्तते। यतः स्वयं
सा रामसमक्षं गन्तुं समर्था, हनुमता निवेदिता सा, पुनः हनुमता साकमपि गन्तुं समर्था, परन्तु रामेणैव मम रक्षा भवेत्, रामभार्यात्वं, रामेणैव भरणीयत्वं, रामेणैव रक्षणीयत्वं मयि सिद्ध्येत्, अहं रामेणैव भार्या, रामस्यैव भार्या भरणीया इति रामभार्यात्वम् एव सिद्ध्येत् इति चिन्तयन्ती यथा स्वरक्षणे स्वस्यापि सामर्थ्यं तेन त्यक्तं, स्वरक्षणे भगवत् सम्बन्धः, भगवत् रक्षणमेव सा प्रतीक्षितवती। अयं गुणः अनेन कविना तत्र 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 कैश्चित् एव शब्दैः प्रकटितः। इदानीम् अस्य सर्गस्य अन्ते महत्त्वपूर्णः कश्चित् श्लोकः, रघुपतिरपि जातवेदो विशुद्धां प्रगृह्य प्रियाम् इति कथयति अयं कविः। एतादृशीं भगवतीं सीतां या महौषधिरिव वर्तते, पीडकानपि तोषयति, तापकानपि शीतलयति, तां देवीम् अयं श्रीरामः जातवेदसि क्षिप्तवान्। अयं रघुपतिरपि जातवेदो विशुद्धां प्रियां स्वीकृत्य इति न लिखति, प्रियां प्रगृह्य इति लिखति। प्रग्रहः कस्य भवति? प्रग्रहणं जडपदार्थस्यैव भवति, चेतनस्य प्रग्रहणं न भवति। प्रगृह्यति इति प्रग्रहः, लगामिति हिन्दीभाषायाम् उच्यते। रश्मिः, अश्वरज्जुः, अश्वानां नियन्त्रिका या रज्जुः वर्तते, तस्याः रज्ज्वाः एव नाम प्रग्रहः, प्रगृह्यते इति प्रग्रहः। प्रियां प्रगृह्य इति लिखति। जडपदार्थमेव प्रगृह्णन्ति लोकाः, इदानीं रघुपति सीतां प्रगृह्णाति, इयं जडपदार्थः वा? उतः इयं कटाक्षं किमर्थं करोति? रघुपतेः सीताग्रहणे रसं नानुभवति अयं कविः। सीतया यः तूष्णीं भावः आस्थितः रावण कारागारे, तस्यां तूष्णीम् अवस्थायां, तूष्णीं भावावस्थायाम् अत्यन्तं विद्धः अयं कविः। रामस्य सीतास्वीकारे विद्धः न भवति, तत्र रसं न पश्यति। प्रियां प्रगृह्य इति लिखति। कुतः? यतः सा जातवेदो विशुद्धाम्। अग्नौ प्रक्षेपानन्तरं सीता स्वीकरणीया वा? अग्नौ प्रक्षेपं विना यथा सीता वर्तते तां झटिति धावित्वा अशोकवनिकां स्वयं गत्वा ताम् आलिङ्ग्य स्वाङ्के रक्षणीया सीता कथं जातवेदसि प्रक्षिप्ता, अतः प्रियां प्रगृह्य इति लिखति। तत्रैव श्लोकस्य अन्ते भुजविजितविमानरत्नाधिरूढः प्रतस्थे पुरीम् इत्यपि लिखति। पुरीं प्रतस्थे इति। अस्माकम् एके गुरवः आसन्, ते अमुं श्लोकं पाठयन्तः किमुक्तवन्तः, पुरीं प्रतस्थे इत्यत्र प्रस्थानक्रिया तावत् अकर्मिका वर्तते, परन्तु अयं कविः पुरीं प्रतस्थे इति सकर्मकत्वेन इमां क्रियां प्रयुयुजे। कः अभिप्रायः अस्ति कवेः? अयं महाकविः वर्तते, अतः अत्र दोषाः अस्माभिः न शङ्कनीयाः। तर्हि कः अर्थः? अयम् अकर्मकः धातुः सकर्मकत्वेन प्रयुक्तवान्। कः अभिप्रायः? अयं कविः चिन्तयति, कालिदासः चिन्तयति, यत् कर्म न भवति, यत् सर्वथा अकरणीयं कर्म, यत् अस्माकं कर्तव्यं न, कृत्यं न, सीतायाः अग्नौ प्रक्षेपः न करणीयमासीत् रामेण, अकर्म अपि राम कर्म कृतवान्, तदपि कृतवान् रामः। यत् न करणीयमासीत् तदपि कृतवान्, अकृत्यमपि कृत्यम् इव आचरितवान्, अकर्म अपि कर्म इव कृतवान् सीतायाः वनौ प्रक्षेपः। अतः मयापि अकर्मकक्रिया सकर्मकत्वेन प्रयुज्यते। कर्म नास्ति अस्याः क्रियायाः, अस्यापि कर्म भवतु, प्रतस्थे पुरीम् इति रसघनतया वर्णयन्ति।
अत्र कवेः प्रयोगे प्रयोगमपि कविः भाषाप्रयोगमपि कविः अन्यथा विपर्यस्यति सीतायाः अग्नौ प्रक्षेपरूपकर्म दृष्ट्वा इति आशयानः कविः अकर्मकक्रियां सकर्मकत्वेन प्रयुङ्क्ते इति किञ्चित् वर्णनं। ततः साक्षादेव अनन्तरसर्गे त्रयोदशसर्गे यादृशं वर्णनं वर्तते तत् अतिविलक्षणम्। एतादृशं वर्णनम् एतादृशी व्यञ्जना भगवता वाल्मीकिना कर्तुं शक्यते, भगवता व्यासेन कर्तुं शक्यते। ततः परम् एतादृशी व्यञ्जना अन्येन केनापि कविना कृता मया नावलोकिता। कथं व्यञ्जनया सर्वत्र उक्त्यैव भवति। सुप्तिं वचनसम्बन्धैः तथा कारकशक्तिभिः इति व्यञ्जना कथं कथं भवति इति परिगणितं वर्तते शास्त्रे। व्यञ्जकानि तत्त्वानि कानि कानि भवन्ति इति। परन्तु अत्र अनुक्तिव्यञ्जना वर्तते, उक्त्यभावेऽपि व्यञ्जना। भगवती सीता कदा अहं रामभद्रेण सङ्गता स्याम् इति तपश्चरन्ती रावणकारागारे भगवती सीता रामेण युक्ता इदानीं पुष्पकारूढा रामभद्रस्य अङ्कगा अयोध्यां प्रति प्रस्थिता वर्तते। तत्र रामाभिधानो हरिः भगवती श्रीरामचन्द्रं कथं पश्यति? रामाभिधानः प्रियः न, रामनामकः मम प्रियः, रामाभिधानः पतिः न कथयति कविः। रामाभिधानो हरिः सर्वेश्वरः अयं तावत् लोकमर्यादानुगुणं कदा केन किं लब्धव्यम् इति दृष्ट्वा तत्तत् पदार्थं तत्र तत्र ददाति। अस्मै एतावत् सुखं दातव्यं देयम्, अस्मै एतावत् सुखं दातव्यं देयम्। एवं नियमानुसारं कार्यं करोति। यः अयं सर्व अदृष्टानां पुण्यपापानां नियामकः सर्वकर्मफलाध्यक्षः भगवान् एव भवति। अतः अयं हरिः। अतः मामपि इदानीं जातवेदो विशुद्धः भवति चेत् अग्नौ प्रक्षेपानन्तरमपि विशुद्धः बहिरागच्छति चेदेव इयम् अयोध्यायां राज्ञी पदम् अर्हति इति चिन्तयन् इव अग्नौ प्रक्षिप्तवान्। अतः इयं भक्तिमती, इयम् अनन्तप्रेमवती, इयम् अनन्यपरायणा शरणागता सर्वमपि सीतायाः गुणजातं विस्मृत्य कुत्र कथं केन नियमेन कार्यं करणीयं, नियमः किं वदति इत्येव पश्यति, हृदयं किं वदति इति न पश्यति। अतः अयं कर्मफलाध्यक्षः हरिः, रामाभिधानः हरिः उवाच। कामुवाच? सः जायाम् उवाच, प्रियां न उवाच, कान्तां न उवाच, जायाम् उवाच। जाया नाम अस्याम् इतः परं धर्मः कर्तव्यः, प्रजोत्पादनं कर्तव्यम्। अतः प्रजोत्पत्तये एव अस्याः स्वीकारः, न तु आत्मनः प्रीत्यै, न तु आत्मनः रसाय, न तु आत्मनः रासिक्याय। किमर्थं सीतायाः परिग्रहः? प्रजोत्पत्तये पूर्वमेव प्रथमे एव सर्गे कथितं प्रजायै गृहमेधिनाम् इति। प्रजायैव गृहैः सह मेधन्ते इमे रघुवंशस्य राजानः। अयमपि तथैव जायाम् इदानीं वदति, प्रजोत्पत्त्यै स्वीकृतां सीताम् इदानीं वदति। किं वदति? विमानमार्गेण गच्छन् नीचैः भूतले यानि निष्पन्नानि ये कथाः निर्वृत्ताः तानि स्थानानि प्रदर्शयति। एवं प्रदर्शने सीतयापि किमपि वक्तव्यं खलु? एवं वा? अत्र एवं जातं वा? आहा, एतद्दर्शनेन मम महान् सन्तोषः। ओहो, एतादृशं स्थलं मा दर्शयतु। अत्र अस्य वधः, तत्र कुम्भकर्णस्य वधः, अत्र रावणवधः, वधस्थानादिकं दृष्ट्वा अहं किं कुर्याम् इति सीतया किमपि वक्तव्यं। सीता किमपि न वदति। भगवान् रामः एव वैदेही पश्यामलयाद्विभक्तम् इति वैदेहीं दर्शयति, किमपि न वदति सीता। सीतायाः या अनुक्तिः वर्तते, सा अनुक्तिः एव विद्रोहः भवता इति वक्तुं शक्यते। यद्यपि सा भगवती वर्तते, अनन्या भास्करेणाहं
अनन्या राघवेणाहं भास्करेण प्रभा यथा इति वदति। अतः रामस्य यद् हृदयं सा एव तस्याः अपि हृदयं। रामस्य हृदये इयं प्रतिष्ठिता, अस्याश्च हृदये रामः प्रतिष्ठितः इति सत्यम्। अतः रामम् अधिक्षिपति सीता इति कथनं न युज्यते, सर्वथा न युज्यते रामायणज्ञानां सन्निधौ तेषां गोष्ठ्यां। परन्तु सामान्यमनुष्यदृष्ट्या पश्यामः चेत् रामं परमात्मत्वेन न पश्यामः, जानकीं परमात्मशक्तित्वेन न पश्यामः, रामं नायकत्वेन पश्यामः, जानकीं नायिकात्वेन पश्यामः चेत् किं भाति? सा विद्रोहम् आचरति इव, अनुक्त्वा, किमपि अनुक्त्वा। यतः कदा रामेण सह अहं कदा सङ्गसीय, कदा अहं तेन सह मधुराः वार्ताः वदेयम् इति अनेकान् मनोरथानाम् अतटान् प्रवाहान् जिरिम्भयन्ती यं सीता इदानीं किमपि न वदति इति अत्याश्चर्यम्। इतः परं सम्पूर्णं सर्गं श्रीरामः एव वदति। 13 सर्गं यावत् भगवतः रामस्यैव कथाश्रावणं वर्तते, स एव प्रवचनकर्ता। 13 सर्गान्ते पुनः भगवत्याः सीतायाः वैभवं ख्यापयति अयं कविः। भरतः श्रीरामचन्द्रं ववन्दे इति न लिखति इति एकः मुख्यः विषयः अत्र। इक्ष्वाकुवंशगुरवे प्रयतः प्रणम्य, इक्ष्वाकुवंशगुरुः वसिष्ठः, वसिष्ठाय प्रणम्य प्रयतः प्रणम्य, इक्ष्वाकुवंशगुरवे प्रयतः प्रणम्य सभ्रातरं भरतम् अर्घ्यपरिग्रहान्ते। भरतः अर्घ्यदानं करोति। भरतात् अर्घ्यदानस्वीकारानन्तरं तं भ्रातरं रघुपतिः अस्वजत, आलिलिङ्ग इति वर्णयति। भरतेन रामचन्द्रस्य पादयोः नतिः कृता इति न वर्णयति, परन्तु अनेन भरतेन भगवत्याः सीतायाः चरणयोः वन्दनं